राधे राधे श्रोतागण, स्वागत है आपका दिव्य शक्तियाँ चैनल में। आज हम एक अत्यंत मधुर और भक्तिपूर्ण स्तोत्र का 108 बार जाप करने जा रहे हैं। राधा रमन गोविंद भक्त काम पूरक नारायण नमस्तुभ्यम त्राहि मां भवसागरत। यह मंत्र भगवान श्री कृष्ण के राधा रमन स्वरूप को समर्पित है। इस मंत्र का नियमित जाप आपके मनोकामनाओं को पूर्ण करता है, आपको भक्ति, प्रेम और आध्यात्मिक उन्नति का मार्ग दिखाता है। आइए पूर्ण श्रद्धा और विश्वास के साथ 108 बार इस दिव्य मंत्र। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधा रमन गोविंद भक्त। काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक। नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं। त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। राधारमण गोविंद भक्त काम प्रपूरक नारायण नमस्तुभ्यं त्राहि मा भवसागरात्। जय श्री राधा रमन गोविंद। आपने यह दिव्य मंत्र 108 बार जपा। अब भगवान स्वयं आपकी भक्तिपूर्ण पुकार अवश्य सुनेंगे। यह जाप आपके मन, चित्त और आत्मा को शुद्ध करता है। इसे नियमित सुनना या जपना जीवन में चमत्कार ला सकता है। यदि आपको यह जाप लाभकारी लगे तो कृपया इस वीडियो को लाइक करें, अपने परिजनों और साथियों तक शेयर करें और दिव्य शक्तियाँ चैनल को सब्सक्राइब कर बेल आइकन दबाना न भूलें। हर दिन एक नया दिव्य मंत्र, आराधना और भक्ति पथ के लिए जुड़े रहें हमारे साथ। राधे राधे। भगवान राधा रमन आपके हृदय में स्थिर रहे। आपके जीवन में प्रेम, शांति और कृष्ण कृपा सदैव बनी रहे। ओम नमो भगवते वासुदेवाय। जय श्री कृष्ण।